अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैया शिक्षा दशम स्कंदे षठो सप्ततितमोध्याय प्रारंभ श्री सुगुवाच अथान्नदपि कृष्णस्य श्रृणु कर्माद्भुतं नृपो किरानरो शरीरस्य यथा सौभपतिर्हतः शिशुपालसखः साल्वो रुक्मेण उद्वाह आगतः जदुभिर्निर्जितो संख्ये जरासन्दादयस्तथा साल्वः प्रतिज्ञाम् अकरोत् सृण्णतां सर्वभूयाम् अजादवां क्षां करिष्ये पौरुषं मम पश्यतु इति मूढो प्रतिज्ञायो देवं पशुपतिं प्रभुम् आराधयामासु नृपो अंशुमुष्टिशकितग्रसन् संवत्सरान्ते भगवान् आशुतोष उमापतिः वरेण छन्दयामासु सर्वं शरणागतं संवत्सरान्ते भगवान् आशुतोषो उमापतिः वरेण छन्दयामासु सर्वं शरणागतम् देवासुरं मनुष्याणां गंधर्वो उरगो रक्षसाम् अवेद्यो अभेद्यो कामगं ब्रवे सजानो वृषिर्भिषाणम् देवासुरो मनुष्याणां गंधर्व उरगो रक्षसाम् अवेद्यं कामगं ब्रवे सजानम् वृषिभीषणम् तथेति गिरीशादिष्टो मयूः परो पुरंजयो पुरं निर्मायो सल्वायो प्रदात् सौभोमयोस्मयम् तथेति गिरीशादिष्टो मयूः परो पुरंजयो पुरं निर्मायो सल्वायो प्रदात् सौभोमयोः स्मयम् स लब्ध्वा कामगं जानम् तमोधाम दुरासदम् स लब्ध्वा कामगं जानम् तमोधाम दुरासदम् जजोदारवतीं साल्वो वैरं विषकृतं स्मरन् निरुद्ध्यो सेनया साल्वो महत्या भरतर्षभो पुरीं बभञ्जो उपवनानि उद्दनानि च सर्वशः स गोपुराणि दाराणि प्रासादक्षालतोलिकः विहारान् स विमानाग्रात् निपेतुः शस्त्रविष्टयोः शिलाद्रुमाश्चाशनयो सर्पा आसारशर्करा प्रचण्डश्चक्रवातो अहुद् रजसाच्छादिता दिशः इति अर्धमाना इत्वार्धमाना सौभेन कृष्णस्य नगरी भृशं नाभोपद्यतो शं राजं स्त्रिपुरेण यथामहि प्रद्युन्मो भगवान् भिक्षो बाध्यमाना निजः प्रजः मा भैष्टेति अवधावद्वीरोरथारूढो महाजसः सात्त्विकश्चारुदेष्णश्च शम्भो क्रूरो सहानुजः हार्दिक्यो भानुविन्दश्च गदश्च शूको सारणौ अपरे च महिष्वाश रथो यूथोपो यूथपः निर्जजोर्दंशिता गुप्ता रथे भाष्योपदातिभिः ततो प्रवब्रीते युध्यं सल्वानां यद्भिः सौ यथा सुराणां विबुधैस्तुमुलं रोमहर्षणं ताश्च शौभपतेर्माया
दिव्यास्त्रै रुक्मिणी सुतः खनेन नाशयामासो नैशं तमो इवोष्णगः। बिबाधो पंचो विंशत्या स्वर्णपुंखै रयो मुखै साल्वस्यो ध्वजिनिपालं सर्वैर्सन्न तपोर्बभि सतेन तारयच्छाल्वम् एकैकेनास्य सैनिकान् दशोभिर्दशोभिर्नेत्रीण बाहुनानि त्रिभिस्त्रिभिः तदद्भूतं महत्कर्म प्रद्युन्नस्य महात्मनः दृष्ट्वा तं पूजयामासुः सर्वे सपरो सैनिकः बहुरूपैकरूपं तादृशं न च दृश्यते मयामयं मयकृतं दुर्विभाव्यं परैरभूत् क्वचिद् भूमौ क्वचिद् बम्नि गिरिमूर्धि जले क्वचित् आलात चक्रवाद भ्राम्यत् सौभं तद्दुरवस्थितं यत्रो यत्रोपलक्षेत सशौभः सः सैनिकः सालवःस्ततोस्ततो अमुञ्चन् शरानो सत्ततो जुथपः सर्वैरग्नि अर्को संस्पर्शैराशि विशो दुरासदै पीड्यमानो पुराणिकः स्वाल्वोऽमुह्यत् परेरितै स्वाल्वानिकोपशस्त्रौहै स्वाल्वानिकोपशस्त्रौहैर्वृषिवीराभृशार्दितः न तत्ययूरनं स्वं स्वं लोकोदयो जिगीषवः सल्वामत्तु दुमानो नाम प्रद्युन्नं प्राकोपीडितः आशाद्दो गदया मौर्बा व्याहतो बनदद्बलि प्रद्युन्नं गदया शीर्णो वक्षःस्थलं अरिन्दमम् अपोवाहोरनात्सूतो धर्मो विद्दारुकात्मजः लब्धो संज्ञो मुहूर्तेन क्रश्नी सारथिम् अववृत् अहो असाधु इदं सुतो जद्रनद् मे अपोसर्पणं न यदूनां कुले यातः न यदूनां कुले जातः न यदूनां कुले जातः श्रूयते रणो विच्छितः विनामाद् क्लीव चित्तेन सुतेन प्राप्तो किल्विषात् किं नो वक्षे अभिसंज्ञं पितरौ रामकेशवौ युद्ध्याद् सम्यग् अपक्रान्तं प्रेष्टःस्तत्रात्मनो क्षमं व्याक्तं मे कथयिष्यन्ति हसन्तो भ्रातृजामयोः क्लव्यं कथं कथं वीर तवान्नैः कथ्यतां मृधे सारथि उवाच धर्मं विजानतायुष्मन् कृतमेतद् मया विभु सुतः कृच्छगतं रक्षे रथीनं सारथिं रथि एतद् विदित्वा तु भवान् मया अपोवाहितो रणात् उपसृष्टः परेनेति मूर्छितो गदया हतः। इति श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिक्यां दशमस्कन्धे शाल्वो युद्धे षठो सप्तोतितमो अध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिक्यां दशमस्कन्धे सप्तो सप्तोतितमोऽध्यायः प्रारम्भः। शिशु उवाच स उपस्पृश्य सलिलं दंशितो धृतो कार्मुकः
नयो माम दुमतः पार्शम विरस विरस्येत्याहो सारथिम विधमन्तं ससैन्यानि दुमन्तं रुक्षिणी श्रुतः प्रतिहत्तो प्रत्यो विद्धत् नाराचैरष्टभिस्मयन् चतुर्भिश्चतुरो वाहनो श्रुतो मेकेन चाहनत् दाभ्यां धनुश्च केतुश्च शरेण अन्येन वै शिरः गदो सात्त्वकी स्वाल्वाद्या जुग्नुः सौभ पतेर्बलं पेतुः समुद्रे सौभेयः सर्वे संचिन्न कंधरः एवं जदूनां सर्वानां निघ्नतामितरेत्वरं युध्यं त्रिनवोरात्रं यदभूस्तुमुलं उल्वनम् इन्द्रप्रस्थं गतः कृष्ण आहूतो धर्मसूनुना राजस्वये अथो निवृत्ते शिशुपाले च संस्थिते कुरु वृद्धाननुज्ञाप्यो मुनिंश्च सश्रुतां प्रथां निमित्तानि अतिघोराणि पश्यन् दारुवतीं जजौ आहो चाहो मिहायत आहो चाहो मिहा आयातो आर्यो मिश्राभिसंगतः राजन्याश्चैद्योपक्षीया नूनं हन्नुः पुरीं मम भिक्षो त्वत्कदनं स्वानं निरूप्यो पुरोरक्षणं सौभञ्च साल्वो राजञ्च दारुकं प्राहो केशवः रथं प्रापयो मे सुतो साल्वस्वान्तिकम् अशु वै सम्भ्रमस्तेन कर्तव्यो मायाभिसौहराणयम् इत्युक्तोश्चदयामासो रथमस्थायो दारुकः विशन्त्यं ददृशु सर्वेशे परे चारुनानुजम् साल्वस्य कृष्णमालोक्यो हतप्रायो बलीश्वरः प्राहरत् कृष्ण सुतायो शक्तिं भीमो रवामृधे त्वामापतन्तीं नभसि महल्कामिवो रंहसा भासयन्तीं दिशः सौरिः सायकै शतोधाच्छिनत् तञ्च षोडशोभिर्विद्या सर्वै तञ्च शरो तञ्च षोडशोभिर्विद्या बाणैः सौभञ्च अखे भ्रमत् अविद्धत् शरो सन्दोहै खं सूर्य इव रश्मिभिः साल्वः सौरेस्तु दुः सव्यं सारङ्ग्यं साङ्गधन्यनः बिभेदेनपतद् हस्तात् सारङ्ग्यमासीत् तदद्भुतं हाहाकारो महानाशीद् अद्भुतां तत्रोपश्यतां निनद्दो सौभर्णाळुच्चैरिदमाहो जनार्दनं यत्तया मूढो नः चक्षुर्भ्रातुर्भार्या हृते क्षतां प्रमत्तः स सभामध्ये त्वया व्यपादितः सखा त्वं तु आद्यो तं त्वाद्यो निशितैर्बाणैरपराजितमानिनं नयामि अपुनरावृतिं यदि तिष्ठेर्माग्रतः श्री भगवान वाचो वृथा त्वं कथसे मन्दो न पश्यसि अन्तिके अन्तकं पौरुषं दर्शयन्ति स्म सुरा न बहुभाषिणः इत्युक्त्वा भगवान् स्वाल्पं गदया भीमवेगया
ततार जत्रु संग्रब्ध स चकंपे बमन अश्रि गदायाम सन्निवृत्तायाम साल्वस्तुअर्थियत ततो मुहूर्त आगतो पुरुषः शिरसा उच्युतं देवक्या प्रहीतो अस्मि इति नत्वा प्राहो वचो रुदन कृष्ण कृष्ण महाबाहु पिता ते पित्ति वत्सल बध्यापो नितः साल्वेन सौनिकेन यथा पशु निशम्य विप्रियं कृष्ण मानसिं प्रकृतिं गतः विमानस्को घृणी स्नेहाद् बभासे प्रकितो यथा कथम रामम असंभ्रांत्यम जिताजेयम सुरासुरै सल्वेन अल्पियसानीतः पिता मे बलवान विधि इति ब्रुवाणे गोविंदे सौवराडो प्रत्युपस्थितः वसुदेवं निवानीय कृष्णं चेदं उवाच स एष ते जनिता तातु जद अर्थम इह जीवसि बधिष्ये विक्षतोस्ते अमुम ईशश्चेत पाहि बालिश एवं निर्भत्सो मायावी खर्गेन अनोकदुन्दुवे उत्कृत शिरो आदाय खस्तम सौभम समाविशत् ततो मुहूर्तम प्रकृतौ अवप्लुतः सबोध आस्ते स स्वजनान् उशंगतः ततो मुहूर्तम प्रकृतौ उपप्लुतः सबोध आस्ते सज्जनान् उशंगतः महानुभावः स्तद् अबुध्याद् असुरीं मायां स्वाल्व पश्रितां मयोदितां ततो मुहूर्तं प्रकृतौ उपप्लुतः स्वबोधो आस्ते सज्जनानुसंगतः महानुभावः स्तद् अबुध्याद् असुरीं मायां स साल्वो प्रसितां मयोदितां न तत्रो दूतं न पितुः कलेवरं प्रबुद्धो आज्यौ समपश्यद् अच्युतः शाप्नं यथा चाम्बरचारिणं रिपुं सौभस्थमालक्यो निहन्तुम् उद्यतः एवं वदन्ति राजर्षि ऋषयः केचनान्नितः यत् स्ववाचो निरुद्धेतो नूनं तेन स्मरन्ति उतः एवं वदन्ति राजर्षि ऋषयः केचनान्नितः यत् स्ववाचो निरुद्धेतो नूनं तेन स्मरन्ति उतः क्व शोको मोहौ स्नेहो वा भयं वा जे अज्ञो संभवा क्व चाखंडितो विज्ञान ज्ञानैश्वर्योस्त्वखंडितः यत्पादुसेवोर्जितयात्मविद्या हिन्नन्ति अनाद्यात्मो विपर्जयो ग्रहं लभन्तो आत्मीयो मनन्तमैश्वरं कुतो नु मोहो परमस्यो सद्गतिः त्वं शस्त्रपूगै प्रहरन्त्यं मोजसा स्वाल्वं सर्वै सौरीरमोघो विक्रमम् विद्धाच्छिनद्धर्मो विद्धाच्छिनद्धर्मो धनुः शिरो मौनिं सौहञ्च शत्रोर्गदयारुरोजः तत्कृष्णहस्तेरीतया विचूर्णितं पपातु तोये गदया सहस्रधा विसृज्य तद्भूतलमस्थितो
गदाम उद्दमो साल्वो अच्युतम अभ्यगाद्रुतम अधावत स गदम तस्यो बाहुं भल्लेन चित्ता अथो रथांग्यम अद्भुतम बधायो साल्वस्यो लयार्क सन्निभम बिभ्रत बभू शार्को इबो दयाचल जहारो तेनैव शिरः सकुंडलम किरीटयुक्तम पुरुषो मायिन हरि वज्रेण वृत्तशो यथा पुरंदरो बभूव हायेति वचस्तदानिनम तस्मिन् निपोतिते पापे शौभे च गदया हते ने दुर्दुन्दुभयो राजन् दिवि देवो गणेरितः सखी नाम पचितिं कुर्वं दन्तो वक्रो रुषा अभगत् इति श्रीमद्भागवत जी महाप्राणे परमहंस संहितायां वैयासिक्यां दशमस्कन्धे शौभवधो नाम सप्तोत्तितमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत जी महाप्राणे परमहंस संहितायां वैयासिक्यां दशमस्कन्धे अष्टो सप्तोत्तितमोऽध्यायः प्रारम्भः। शिशुकुवाच शिशुपालस्य साल्वस्य पौण्ड्रीकस्यापि दुर्मतिः परलोकगतानाञ्च कुर्वं पारक्षो सौहृदम् एकः पदातिः संक्रुद्धो गदापानिः प्रकम्पयन् पद्भ्याम् इमां महाराजो महासत्तो व्यदृशत त्वं तथायन्तम् आलक्ष्यो त्वं तथायन्तम् आलक्ष्यो गदामादाय सत्तरम् अवप्लुतो रथात् कृष्णः सिन्धुं वेलेव प्रत्यधात् गदामुद्दमो कारुषो मुकुन्दं प्राहो दुर्मदः दिष्टा दिष्टा भवानद्दो मम दृष्टिपथं गतः त्वं मातुलेयो नः कृष्ण मित्तध्रुं मां जिघांससि अतः स्त्वां गदया मन्दो हनिष्ये वज्रकल्पया तर्हि आनृणी मुपैमि अज्ञो मित्राणां मित्रवत्सलः बन्धुरूपमरिं हत्या व्याधिं देहोचरं यथा तर्हि अनृणीम् उपैमि अज्ञो मित्राणां मित्रवत्सलः बन्धुरूपमरिं हत्वा व्याधिं देहोचरं यथा एवं रुक्षै स्तदून वाक्यै एवं रुक्षै स्तुदान एवं रुक्षै स्तुदान वाक्यै कृष्णं तत्रोरिवो दीपम् एवं रुक्षैस्तुदानवाक्यै कृष्णं तत्रैरिवदीपं गदायातरयत् मूर्धि सिंहोवद्व्यानदत् च स गदयाभिहतोऽपि अजौ न चचालो यदुद्वह कृष्णयोऽपि तमहं गुर्वा कौमोदख्यास्तनान्तरे गदा निर्भिन्नहृदयो उद्भवमनोरुधिरं मुखात् पसार्जो केशो बाहवाङ्घ्रीन् धरण्यां न्यपद्यत् व्यासुः ततो सूक्ष्मतरं ज्योतिः कृष्णम् आविशद् अद्भुतं पश्यतां सर्वभूतानां जथा चैद्यो बधे नेप विदुरथस्तु तद्भात्रा
विदुरथस्तु तद्भ्राता भातृशोको परिप्लुतः आगच्छत् असि चरमाभ्याम मुच्छा संस्तज्जिघांसया तस्योचापततः कृष्णचक्रेण क्रूरनेमिना शिरोजहारुराजेन्दु सकिरीटं सकुण्डलम् एवं सौभाञ्चो साल्वञ्चो दन्तो वक्रं सहानुजं हत्वा दुर्विषहान अन्वैरीडितः सुरो माधवै एवं सौभाञ्चो साल्वञ्चो दन्तोवक्रं सहानुजं हत्वा दुर्विषहान अन्वैरीडितः सुरो माधवै मुनिभिः सिद्धो गन्धर्वैर्विद्वाधरो महोरगै अप्सरोभिः पितृगणैर्यक्षैर्किन्नरोचारणै उपगीयमानो विजयोः सुकु उपगीयमानो विजयोः कुसुमैरभिवर्षितः भृतश्च वृषिप्रवरैर् विवेशालङ्कृतां पुरीम् उपगीयमानो विजयोः कुसुमैरभिवर्षितः भृतश्च वृषिप्रवरैर्विवेशालङ्कृतां पुरीम् एवं जगेश्वरः कृष्णो भगवान् जगदीश्वरः यते पशुदृष्टीनां निर्जितो जयतीति स श्रुत्वा युद्धोद्यमं रामः कुरूणां सह पाण्डवै तीर्थाभिषेकव्याजेन मध्यस्थः प्रजजौ किल सात्वा स्नात्वा प्रभासे स्वन्तर्पो देवर्षि पितृमानवान् सरस्वतीं प्रतिश्रुतं जजुः ब्रह्मो न संवृतः पृथुदकं बिन्दुसरस्त्रितकूपं सुदर्शनं विशालं ब्रह्मतीर्थञ्च चक्रं प्राचीं सरस्वतीं जमूनाम् अनुजान्येव गङ्ग्याम् अनु च भारत जगामनैमिषं यत्रो ऋषयोः शत्रुमाससे यत्रो ऋषयोः शत्रुमाशति तामागतम् अभिप्रेतो मुनयोः दीर्घशत्रिणः अभिबन्धो यथान्नायं प्रणम्योत्थायोचार्चयन् सोऽर्चितः सपरिवारः कृतासनपरिग्रह रोमहर्षणमासीनं सहर्षे शिक्षो मक्षत अप्रोत्तुत्थायीनं सूतम् अकृतो प्रहुवनाञ्जलिम् अध्यासिनञ्च तान् विप्रांश्च चुक्कोपो उद्विक्षो माधवः कस्मादसौ इमान् विप्रान् अध्यास्ते प्रतिलोमयः धर्मोपालांस्तथैवास्मान् वदमर्हति दुर्मतिः ऋषेर्भगवतो भूत्वा शिष्यो अधीत्वा बहूनि च सेतिहासपुराणानि धर्मशास्त्राणि सर्वशः ऋषेर्भगवतो भूत्वा शिष्यो अधीत्वा बहूनि च सेतिहासपुराणानि धर्मशास्त्राणि सर्वशः अदान्तस्याभिनीतस्य वृथा पण्डितमानिनः न गुणायो भवन्ति स्म नटस्य बाजीतात्मन आत्मनः एतदर्थो हि लोके अस्मिन् अवतार मया कृतः बध्यामे धर्मोद्धयिनस्तेहि पातुकी चानु अधिकः एतदर्थो हि लोके अस्मिन् अवतारो मया कृतः बध्यामे धर्मोद्धयिनस्तेहि पातकी च नोऽधिकः एतावद् उक्ता भगवान् निवृत्तो असद्वधादपि भावित्वाच्
त्वं कुशाग्रेण करस्तेन अहनात् प्रभु हा हेति वादिनः सर्वे मुनयुः खिन्नमानसा उचुः संकर्षणं देवं अधर्मस्ते कृतः प्रभु अस्यो ब्रह्म्यासनं दत्तम् अस्माभिर्जदुनन्दन आयुश्चात्मक्लमं तावत् जावत् शत्रुं समापते अजानो त्वयि वाचोरि त्वस्तया ब्रह्मबोधो यथा योगेश्वरस्य भवतु नाम्ना योगि नियामकः अजानत्वैवाचोरितस्तया ब्रह्मवधो यथा योगेश्वरस्य भवतु नाम्ना योगि नियामकः यदि एतत् ब्रह्महत्यायः पावनं लोकपावनं चरिष्यति भवानो लोको संग्रहो अन्नो चोदितः श्री भगवान वाचो चरिष्ये बधो निर्वेशम लोकानुग्रहो कामया नियमः प्रथमे कल्पे जावन सतु विधीयतां श्री भगवान वाचो चरिष्ये बधो निर्वेशम लोकानुग्रहो कामया नियमः प्रथमे कल्पे जावानो सतु विधीयतां दीर्घो मायुर्वतैस्तस्यो सत्त्वम् इन्द्रियमेव च आशासितं यत् तद्ब्रूतो साधये योगमायया ऋषयोचु अस्त्रस्यो तवो वीर्यस्य मृत्योरस्माकम् एव च यथा भवेद् वचः सत्यं तथा रामो विधीयतां श्री भगवान वाचो आत्मा वै पुत्र उत्पन्न इति वेदानुशासनं तस्मादशो भवेद् वक्ता आयुरिन्द्रियो सत्त्वान् किं वः कामो मुनिश्रेष्ठा वृत्त्याहं करवाण्यथो अजानतः तु अपचितिं यथा मे चिन्ततां बुधा ऋषयौचु इल्बलस्य श्रुतो घोरो बल्बलो नाम दानवः सदुषयति न शत्रुमित्तो पर्वणि पर्वणि ऋषयौचु इल्बलस्य श्रुतो घोरो बल्बलो नाम दानवः सदुषयति न शत्रुम् इत्तो पर्वणि पर्वणि तं पापं जहि दशार्हो स्तन्न शुश्रूषणं परं पुयोश्रणीतो विन्मूत्रसु रामांसाभिवर्षितं त्वं पापं जहि दशार्हो तन्न शुश्रूषणं परम् पुयोश्रोणीतो बिन्मूत्रसु रामांसाभिवर्षिणम् ततश्च भारतं वर्षं परित्वो सुसमाहितः चरित्वा द्वादशो मासां स्थितो स्नानी विशुद्धसि इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां दशमस्कन्धे बलदेवचरिते बलबलोवधोपक्रमो नाम अष्टसप्ततितमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत परमहंस संहितायां वैयासिक्यां दशमस्कन्धे एकोनाशीतितम अध्यायः प्रारम्भः। श्री शुक उवाच ततो पर्वणि उपावृत्ते प्रचण्डः पांशुवर्षणः भीमो वायुरभुद्राजन् पुयो गन्धस्तु सर्वशः ततो अमेध्योमयं वर्षं बल्वलेन विनिर्मितम् अभवद्यज्ञशालायां
सो अन्न दृश तो शूलदृक्। श्री सुकुवाच ततः पर्वणि उपावृत्ते प्रचण्डः पांशुवर्षणः भीमो वायुरभुद्राजन् पुयो गन्धस्तु सर्वशः ततो अमेध्यमयं वर्षं बलबलेन विनिर्मितम् अभद्यज्ञशालायं सो अन्न दृश्यतो शूलधृक्। तं विलक्ष्य बृहत्कायं भिन्नाञ्जनचयूपमं तप्तो ताम्रो शिखाश्रुषं दंष्ट्रोग्रो भ्रुकुटिमुखं सस्मारु मुसलं रामः परो सैन्य विदारणं हलञ्च दैत्यो दमनं ते तूर्णम् उपोतस्थु तमाकृशो हलाग्रेण बलबलं गगनेचरं मुशालेन अहनत् क्रुद्धो मूर्धि ब्रह्मद्रुहं बलः सौ अपतद्भुवि निर्भिन्नो ललाटश्रिक् समसृजन् मुञ्चन् आर्तस्वरं शैलो यथा वज्रोहतो अरुणः संस्तुतो मुनयो रामं प्रजुज्याबीतोथाशीषः अभ्यसिञ्चन् महाभागा वृत्तघ्नं विबुधा यथा वैयन्तीं ददूर्मालं श्रीधामां लानो पङ्कजां रमायो वाससी दिव्ये दिव्यानि अहोरा अवरणानि च वैयन्तीं ददूर्मालं वैयन्तीं ददूर्मालं श्रीधामं लानो पङ्कजां रमायो वाससी दिव्ये दिव्यानि अवरणानि च अथो त्वयिरभ्यनुज्ञतः कौशिकीं एतो ब्राह्मणैः स्नात्वा सरोवरम् अगाद् यतो सरोषुराश्रवत् अनुस्रोतेन सरसुं प्रयागम् उपगमस स्नात्वा त्वत्सन्तर्पो देवादीनजगाम पुलहाश्रमम् गोमती गण्डकीं स्नात्वा विपासां श्रोण आप्लुतः गदया गत्या पितृनिष्ठा गङ्गासागरो सङ्गमे उपस्पृशो महेन्द्राद्रौ रामं दृष्ट्वाभिवाद्य च सप्तो गोदावरीं वेनां पम्पां भीमो रथिं ततः स्कन्ध्यं दृष्ट्वा जजौ रामः श्रीशैलं गिरिशालयं द्रवीडेषु महापुण्यं दृष्ट्वाद्रिं वेङ्कटं प्रभुः कामो कोशिञ्च पुरीं काश्नीं कावेरीञ्च स्वरिद्वरां श्रीरङ्गाख्यं महापुण्यं यत्रो सन्निहितो हरिः ऋषभाद्रिं हरेः क्षेत्रं दक्षिणां मथुरां तथा सामुद्रं सेतुम् अगमत् महापातुको नाशनं तत्राजूतो मदाद् धेनुर्वामुनिभ्यो हलायुधः कृतो मालां ताम्रपर्णिं मलयञ्चोकुलाचलम् तत्राजूतम् अदाद् धेनुर्ब्राह्मणेभ्यो हलायुधः कृतमालं ताम्रपर्णिं मलयञ्चोकुलाचलम् तत्रागस्तं समासीनं नमस्कृत्वाभिवाद्य च जजितहस्तेन चाशिभिरनुज्ञातो गतो अर्णवं दक्षिणं तत्रो कन्याख्यां दुर्गां देवीं ददर्शस ततो फाल्गुनमाश्चाद्यो पञ्चाप्सरसमुत्तमं विष्णुः सन्निहितो यत्रो स्नात्यास्पर्शद् गवायुतं
ततो अभिव्रजो भगवान केरलास्तो केरलांस्तु त्रिगर्तानो गोकर्णाख्यम शिव क्षेत्रम सान्निध्यम यत्रो धुर्यटिः आर्यं दैपायनीं दृष्ट्वा शूर्पारोकम् अगाध बलः तापीं पयस्नीं निर्विंध्याम उपोस्पृशाथो दंडकम् प्रविशो रेवामगमाद यत्रो माहिष्मती पुरी मनु तीर्थम उपोस्पृशो प्रभासम पुनरागमत श्रुत्वा दीयै कथ्यमानं कुरु पांडव संयुगे सर्वो राजन्यं निर्धनं भारमेने हृतं भुवः श्रुत्वा दीयै कथ्यमानं कुरु पांडव संयुगे सर्वो राजन्यं निर्धनं भारमेने हृतं भुवः स भीमो दुर्योधनयोर् गदाभ्याम युद्धतो मृधे बारिशानो विनाशनम जगामो जदुनंदनो युधिष्ठिरस्तु त्वं दृष्ट्वा जमौ कृष्णो अर्जुनोऽपि अभिवाद्या भवं स्तुषिं किं विवक्षुरिहागतः युधिष्ठिरस्तु त्वं दृष्ट्वा जमौ कृष्णार्जुनौ अपि अभिवाद्या भवं स्तुषिं किं विवक्षुरिहागतः गदापानि उभौ दृष्ट्वा संरब्धौ विजयिषिणौ गदापानि उभौ दृष्ट्वा संरब्धो विजयैषिणौ मंडलानि विचित्राणि चरन्तौ इदम् अवोवृत् जुबां तुल्यबलौ वीरौ हे राजन् हे वृकोदर एकं प्रणाधिकं मन्ये उतैकं शिक्षयाधिकं तस्मादेको तरस्येहो जुवयोः समवीर्जयोः न लक्षते जयो अन्न विरमत्वाफलोरनः तस्मादेको तरस्येहो जुवयोः समवीर्जयोः न लक्षते जयो अन्न विरमतु अफलोरनः न तद्वाक्यं जगृहतुर्बद्धो वैरौ निपार्थवत् न तद्वाक्यं जगृहतुर्बद्धो वैरौ निपार्थवत् अनुस्मरन्तौ अन्यं दुरुक्तं दुष्कृतानि च दिष्टं तदनुमन्यानो रामोदारावतीं जजौ उग्रसेनादिभिः प्रीतिर्ज्ञातिभिः समुपागतः त्वं पुनर्नैमिषं प्राप्तो ऋषयो अजाजयन्मुदा तं पुनर्नैमिषं प्राप्तं ऋषयो अजाजयन्मुदा क्रतुरङ्गं क्रतुभिः सर्वैर्निवृताखिलविग्रहं तेभ्यो विशुद्ध्यं विज्ञानं भगवान् व्यातरद्विभुः जेनैवात्मनि अदु विश्वमात्मनं विश्वगं विदुः स्वपत्न्यावभृतस्नातो ज्ञातिबन्धुसुहृद्वितः रेजे स्वज्योत्स्नायेवेन्दु सुवासः सुष्ठु अलङ्कृतः स
स्वापत्न्यावभृत स्नातु ज्ञाति बंधु सुहृद पिता रेजे स्व ज्योत्स्नायेवेन्दु सुवासः सुष्ठु अलंकृतः ईदृक् विधानि असंख्यानि बलस्यो बलशालिनः अनंतस्वाप्रमेयस्यो मयामर्तस्यो सन्तिहि जो अनुस्मरेत रामस्यो कर्माणि अद्भुतकर्मणः सायं प्रातोरनन्तस्यो विष्णुः सद्वैतो भवेत् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयाशिक्षा दशमस्कन्धे बलदेव तीर्थयात्रा निरूपणं नामैको नाशीति तमो अध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयाशिक्षा दशमस्कन्धे आशीतितमोऽध्यायः प्रारम्भः। श्रीराज उवाच भगवान् जानी च अन्यानि मुकुन्दस्य महात्मनः वीर्याणि अनन्तवीर्यस्य श्रोतुमिच्छामहे प्रभो को नु श्रुत्वा सकृद्ब्रह्मन् उत्तमो श्लोको सत्कतः विरमेतो विशेषज्ञो विषन्नः कामो मार्गनै शापाको जया तस्य गुणानो गृणीते करौ च तत्कर्म करौ मनश्च शापाको जया तस्य गुणानो गृणीते करौ च तत्कर्म करौ मनश्च स्मरेद् वसन्तं स्थिरजङ्गमेषु शृणोति तत्पुण्यकथा सकर्णः शिरस्तु तस्य उभयो लिङ्गमानमित् तदेव यत् पश्यति तद्हि चक्षुः अङ्गानि विष्णोरथो तज्जनानां पादोदकं जानि भजन्ति नित्यम्। सुतोवाचो विष्णुरातेन संस्पृष्टो भगवान् वद्रायणी वासुदेवे भगवती निमग्नो हृदयो अवोवृत् श्रीसुकुवाच कृष्णस्वासीद् सखा कश्चित् ब्राह्मणो ब्रह्मवित्तमः विरक्तः विरक्तो इन्द्रियार्थेषु प्रशान्तात्मा जितेन्द्रियः जद्रिच्छयोपपन्नेन वर्तमानगृहाश्रमी तस्यो भार्या कुचैलस्य क्षुत्क्षामा च तथाविधा पतिव्रता पतिं प्राहो म्लायता वदनेन सा दरिद्रं सिदमाना वै वेपमानाभिगम च ननु ब्रह्मन् भगवतः साक्षात् श्रियः पतिः ब्रह्मणश्चो शरण्यश्चो भगवान् सत्तर्षवः तमुपैहि महाभागो साधूनां च परायणं दास्यति द्रविणं भूरि सिदते ते कुटुम्बिने आस्ते अधुना दारवत्यां भोजो वृषि अन्धकेश्वरः स्मरतः पादकमलात्मनम् उपिजच्छति आस्ते अधुना दारवत्यां भोजो वृषि अन्धकेश्वरः स्मरतः पादकमलम् आत्मानम् उपिजच्छति किं नु अर्थो कामानो भजतो नात्तोऽभीष्टानो जगद्गुरुः स एवं भार्यया विप्र बहुशः प्रार्थितो मुहु अयं हि परमलाभ उत्तमश्लोकदर्शन स एवं भार्यया विप्र बहुशः प्रार्थितो मुहु अयं हि परमो लाभ उत्तमश्लोकदर्शनम् इति सञ्चिन्तो मनसा गमनाय मतिं दधे उपि अस्ति उपायनं किञ्चिद् गृहे कल्याणे दीयतां जाचित्वा चतुरो मुष्ठिनो विप्रानो पृथुकुटुण्डला तुण्डलान् चैलोखण्डेन तानो बद्ध्वा भर्ते प्रदाद् उपायनं
शौतान आदायो विप्राग्रहो प्रजजो उदारकाम किल कृष्ण दर्शनम मह्यम कथम साद इति चिंतयन त्रीनी गुल्मानी अतीतायो त्रिशह कक्षाश्च सदिय विप्रो अगमद अगमद आंधो वृषीनाम गृहेषु अच्युतो धर्मिनाम गृहं दाष्टो सहस्राणां महिषीनां हरिद्विजः विवेशैकतं श्रीमद् ब्रह्मानन्दं गतो यथा तं विलक्ष्याच्युत दूरात् प्रिया अपा प्रिया पर्यांकमास्थितः तं विलक्ष्याच्युत दूरात् प्रिया पर्यांकमास्थितः सहसोत्थायो चाभ्यत्तो दोभ्यां पर्जोग्रहित मुदा शक्षुः प्रियस्य विप्रसेर्रङ्गो संज्ञातिनिवृतः प्रीतो व्यमुञ्चद् अविन्दुनेत्राभ्यां पुष्करीक्षणः शक्षुः प्रियस्य विप्रसेर्रङ्गो संज्ञातिनिवृतः प्रीतो व्यमुञ्चद् अविन्दून नेत्राभ्यां पुष्करीक्षणः अथोपो वेशो पर्यांके स्वयं शक्षुः समर्हणं उपोहृता वनिजास्यो पादौ पादाबने जनिः अथोपो वेशो पर्यांके स्वयं शक्षुः समर्हणं उपोहृता वनिजास्यो पादौ पादाबने जनिः अग्रहीत शिरसा राजन भगवान लोकपावनः बलिम्प्यात् दिव्यो गंधेन चंदना गुरु कुमकुमै धूपै सुरभिर् मित्रं दीपावलिभिर् मुदा अर्चयित्वा वेद्यो तंबूलं गाञ्च स्वागतम् अवोब्रीत् कुचैलं मलिनां क्षामं दीयं धननिष्वन्तम देवी पर्यचरत् साक्षात् चामरो व्यजनेन वै अन्तः पुरो जनो दृष्ट्वा कृष्णेन अमलकीर्तिना विस्मित अभूत् अतिप्रीत्वा अवधूतं सभाजितं किम् अनेन कृतं पुण्यम् अवधूतेन भिक्षुणा श्रियाहिनेन लोके अस्मिन् गर्हितेन अधमेन च जो असौ त्रिलोक गुरुना श्रीनिवासेन संवृतः पर्यांकस्थं श्रियं हत्वा परिशक्तो अग्रजो यथा जो असौ त्रिलोक गुरुना श्रीनिवासेन संवृतः पर्यांकस्थं श्रियं हित्वा परिशक्तो अग्रजो यथा कथयान चक्रूर गाथा पूर्वा गुरुकुले सतो कथयान चक्रूर गाथा कथयान चक्रूर गाथा पूर्वा गुरुकुले सतो आत्मनोर्लीलिता राजन् करो गृजो परस्परं कथयान् चक्रूर्गाथः पूर्वा पूर्वा गुरुकुले शत आत्मनोर्ललिता राजन् करो गृजो परस्परं शिवभगवान् वाचो अपि ब्रह्मन् गुरुकुलाद् भवता लब्धदक्षिणात् समावृत्तेन धर्मज्ञ भार्योड़ा स सदृशी नवा प्रायो गृहेषु ते चित्तम् अकाम विहितं तथा नैवाति प्रियते विद्वन् धनेषु विदितं हिमे केचित् कुर्वन्ति कर्माणि कामैराहत चेतसः त्यजन्तः प्रकृतिर् प्रकृतिर् दैवी प्रकृति दैर बिरजो था हो लोक संग्रह।
केचिद कुरु केचिद कुर्वन्ति कर्माणि कामैराहत चेतसः त्यजन्तः प्रकृति द्वैर बिरजम बिरजाथाहो लोकसंग्रहम केचिद कुर्वन्ति कर्माणि कामैराहत चेतसः त्यजन्तः प्रकृतिर प्रकृतिद्वैर बिरजाथाहो लोकसंग्रहम केचिद कुर्वन्ति कर्माणि कामैराहत चेतसः त्यजन्तः प्रकृतिद्वैर्बिरजाथाहो लोकसंग्रहम् क्वचिद् गुरुकुले वासं ब्रह्मन् स्मरसि नौ यतः द्वयो विज्ञायो विज्ञेयं तमसो पारम् अश्नते स वै सत्कर्मणां साक्षात् द्विजातेरिह सम्भवः आद्यो अंगो यत्राश्रोमीणां तथाहं ज्ञानदो गुरुः स वै सत्कर्मणां साक्षात् द्विजातेरिह सम्भवः आद्यो अंगो यत्राश्रमीणां यथाहं ज्ञानदो गुरुः ननु अर्थो को विदा ब्रह्मन् वर्णाश्रमो वतामिहो जे मया गुरुना वाचा तरन्ति अंजो भवार्णवम् नाहम् इज्जा प्रजातिभ्यां तपसो उपशमेन वा तुष्येयं सर्वभूतात्मा गुरु शुश्रूषया यथा उपि न स्मर्जति ब्रह्मन् वृत्त्वं निवोषतां गुरु गुरुदारैश्चोदितानां मिन्धन आनयने कचित् प्रविष्टां महारण्यम् अपत्तौ समः द्विज वातो वर्षमभूत्तिब्रं निष्ठुरः स्तनयत्नुवः प्रविष्टां महारण्यम् मापत्तौ सुहृ सुमह द्विज प्रविष्टानं महारण्यं प्रविष्टानं महारण्यं अपत्तौ प्रविष्टानं महारण्यं अपत्तौ सुमह द्विज वातवर्षम् अभूत्तीव्रं निष्ठुरः स्तनयोत्नवः सूर्योश्चास्तं गतोस्तावत्तमसा चावृता दिशः निम्नं कूलं जलोमयं न प्रज्ञायतो किञ्चन वयं भृशं तत्रो महानीलाम्बुभिर्निर्हन्यमाना मुहुरम्बुसंप्लवे दिशो अविदन्त अथो परस्परं वने गृहीतहस्ता परिबभ्रीमातुरा एतद्विदित्वा उदिते रवौ सन्दीपनेर्गुरोः अन्वेष्यमानो न शिष्यानाचार्यो अपश्यद् आतुरान् अहो हे पुत्रका जियम अस्मद् अर्थे अति दुःखिता आत्मा वै प्राणिनां प्रेष्टः स्तम अनादृतो मत्परः एव एतदेव हि एतदेव हि सशिष्यै कर्तव्यं गुरुनिष्कृतम् एतदेव हि सशिष्यै कर्तव्यं गुरुनिष्कृतं यद्वै विशुद्धभावेन सर्वार्थात्मार्पणं गुरु तुष्टो अहं भो दियो श्रेष्ठः सत्यः सन्तु मनोरथा छन्द्यांसि अजातजामिनी भवन्तु इहो परत्र च इत्थं विधानि अनेकानि वसतां गुरुवेश्मनि गुरोरनुग्रहेणैव पुमानो पूर्णः प्रशान्तै श्री ब्राह्मणवाच किम अस्माभिरनिवृत्ति देवदेव जगद्गुरो भवता सत्यकामेन जेषां वासो गुरौ अभूत् यस्य छन्दमयं ब्रह्म देहे
आवपनम विभु श्रेयसाम तस्सो गुरु सुबासो अत्यंतो विरंबनम इति श्रीमद्भागवत महापुराण परमहंस संहितायां भैया शिक्षां दशम स्कंदे श्री रामचरिते अशीतितमोऽध्यायः समाप्तः। अथो श्रीमद्भागवजी महापुर परमहंस संहितायां भैया शिक्षा दशम स्कंदे एकाशीतितमोऽध्यायः प्रारंभः। श्री सुकुवाच स इत्थं द्विजो मुख्येन सहोषं कथयन् हरिः सर्वभूतो मनो अभिज्ञः स्मयमानो उवाच तं ब्रह्मण्यो ब्राह्मणं कृष्णो भगवान् प्रहसं प्रियं प्रेम्णा निरीक्षन्नैव प्रेक्षन् खलु सतां गतिः। श्री भगवान् उवाच किम् उपायनम् आनीतं ब्रह्मन् मे भवता गृहात् अनुमपि उपाहृतं भक्तै प्रेम्णा भूरियेव मे भवेत् भूरियोऽपि अभक्तो उपहृतं न मे तोषाय कल्पते पत्रं पुष्पं फलं तोयं जो मे भक्ता प्रयच्छति तदहं भक्ति उपहृतम् अस्मामि प्रजतात्मनः। इत्युक्तो योऽपि द्विजस्तस्मै विडितः पतये श्रियः पृथुकोपश्रितिं राजं न प्रायच्छत् अवाङ्मुखः सर्वभूतात्म सर्वभूतात्मदिक्साक्षात् तस्यागमनकारणं विज्ञाय चिन्तयन्नायं श्रीकामो मा भजेत् पुरा पत्यः पतिव्रतायन्तु सखा प्रिय चिकीर्षया प्राप्तो मां पश्यो दस्यामि सम्पदो अमर्तो दुर्लभः। इत्थं विचिन्तो वशनाच्चिरोबध्यान द्विजान्मनः स्वयं जहारो किमिदम् इति पृथुकतण्डुलान् नोनु एतदुपनीतं मे परमप्रणानं सखे तर्पयन्ति अङ्गो मां विश्वमेते पृथुकतुण्डलः नोनु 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 एतत् उपनीतं नोनु एतत् उपनीतं नोनु एतत् उपनीतं नोनु मे नोनु एतत् उपनीतं मे परमप्रणनं सखे तर्पयन्ति अङ्गो मां विश्वमेते पृथुकतण्डुलः। इति मुष्टिं सकृज्जग्धा द्वितीयां जग्दुमादधि तावत् श्रीर्जगृहे हस्तं तत्परा परमेष्ठिनः एतावतालं विश्वात्मनो सर्वसम्पदसमृद्धये अस्मिन् लोके अथवा मुस्मिन् पुंसस्त्वत्तोषकारणम् एतावतालं विश्वात्मनः सर्वसम्पत्समृद्धये अस्मिन् लोके अथवा मुस्मिन् पुंसस्त्वतो तत्तोषकारणम् एतावतालं विश्वात्मन् सर्वसम्पत्समृद्धये अस्मिन् लोके अथवामस्मिन् पुंसस्तुस्तत्तोषकारणं ब्राह्मणः हस्तन्तु रजनीम् उषित्वा च्युतमन्दिरे भूत्वा पीत्वा सुखं मेने आत्मानं स्वर्गतं यथा शोभूते विश्वभावेन स्वसुखेन अभिवन्दितः जगामशालयं तातो
पत्थोनु ब्रजो नंदितः सचालब्ध्याधनं कृष्णात् न तु जाचितो बानु स्वयं सगृहानो विडितो अगच्छद् महद्दर्शनो निवृतः अहो ब्रह्मन्न देवस्य दृष्ट्वा ब्रह्मणतो मया यद्दरिद्रतमो लक्ष्यम् आश्लिष्टो बिभ्रतो उरसि काहं दरिद्रो पापीयानो कृष्णोऽसि निकेतनः ब्रह्मबन्धुरिति स्माहं बाहुभ्यां परिरमित काहं दरिद्रो पापीयानो कृष्णोऽसि निकेतनः ब्रह्मबन्धुरिति स्माहं बाहुभ्यां परिरमितः निवासितः प्रिया जुष्टे पर्यांके भ्रातयो यथा महिषा विजितः शान्तो बालो वैजो नो हस्तया शुश्रूषया परमया पादो संवहन् शुश्रूषया परमया पादो संवाहनादिभिः पूजितो देवदेवेन विप्रदेवेन देववत् सर्गापो वर्गयोः पुंसां रसायां भुवि सम्पदां सर्वासामोपि सिद्धीनां मूलं तच्चरणार्चनम् अधनो अयं धनं प्राप्यो माद्यत् मुच्चैर्न मां स्मरेत् इति कारुणिको नूनं धनं मे अभुरि नाददात् अधनो अयं धनं प्राप्यो माद्यत् मुच्चैर्न मां स्मरेत् इति कारुणिको नूनं धनं मे अभुरि नाददात् इति तच्चिन्तयन् अन्तः प्राप्तो निजो गृहान्तिकं सूर्यानलेन्दुशङ्काशैर्विमानैः सर्वतोवृतं विचित्रो उपोवनोद्दानैः कुयद्विजो कुलाकुलैः प्रोत्फुल्लो कुमुदाम्भोजो कल्यारोत्पलो बारिभिः जुष्टं सालङ्कृतैः पुंभिस्त्रीभिश्च हरिणाक्षिभिः किमिदं कशोवास्थानं कथं तदिदम् इति अभूत् जुष्टं सालङ्कृतैः पुंभिः स्त्रीभिश्च हरिणाक्षिभिः किमिदं कशोवास्थानं कथं तद् इदम् इति अभूत् एवं मीमांसमानानम् एवं मीमांसमानम् एवं मीमांसमानं तं नरा नार्यो अमरो प्रभा प्रत्यागृह्णन् महाभागं गीतवाद्येन भूयसा पतिमागतं मा कर्णो पत्नी ऊर्ध्वर्याति संभ्रमा निश्चक्राम गृहात्तूर्णं रूपिणी श्रीदेवावलयात् पतिमागतो मा कर्णो पत्नी ऊर्ध्वर्याति सम्र ऊर्ध्वर्षाति सम्मदा एवं मीमांसमानानां तं नरानार्जो अमरो प्रभा प्रत्यगृह्णन् महाभागं गीतवाद्येन भूयसा पतिम् आगतो मा कर्णो पत्नी उद्धर्षाति संभ्रमा निश्चक्राम गृहात्तूर्णं रूपिणी श्रीरिव आवलयत् पतिव्रता पतिं दृष्ट्वा प्रेमोत्कण्ठाश्रुलोचना मिलिताख्यानम् पतिव्रता पतिं दृष्ट्वा
प्रेमोत्कंठा श्रुलोचना मिलिताक्षं मदन बुद्ध्या मनसा परिस्वज्य पतिव्रता पतिं दृष्ट्वा प्रेमोत्कंठा श्रुलोचना निमिलिताक्षी अनमद बुद्ध्या पतिव्रता प्रतिम दृष्ट्वा प्रेमोत्कंठा श्रुलोचना मिलिताक्षी अनमद बुद्ध्या मनसा परिससज्जे पतिव्रता पतिम दृष्ट्वा प्रेमोत्कंठा श्रुलोचना मिलिताक्षी अनमद बुद्ध्या मनसा परिससज्जे पत्नीं भिक्षो विस्फुरन्तीं पत्नीं भिक्षो विस्फुरन्तीं देवीं विमानिकीमिव दासीनां निष्कोकंठीनां मध्ये भ्रांतिं सविस्मितः प्रीतः स्वयं तया युक्तः प्रविष्टो निजमन्दिरं मनिः स्तंभो सतोपेतम् महेन्द्र भवनम यथा पयः फेनो निवहा सज्ञा दान्त्या रुक्मो परिच्छदः पर्यांक्या हेमो दण्ड्यानि चामरो व्यजनानि च आसनानि च हैमानि मृदुपोस्तरणानि च मुक्ता दामो विलम्बिनि वितानानि दुमन्ति च स्वच्छो स्फटिककुड्डेषु महामारकतेषु च रत्नोद्दीपानो भ्राजमानानो ललनारत्नसंयुतः विलक्यो ब्राह्मणस्तत्र समृद्धिः सर्वसम्पदां तर्कयामासो निर्व्याघ्रः स्वसमृद्धिम् अहेतुकीं नूनं वतैत्वत् ममो दुर्भगस्यो शश्यद्दरिद्रस्यो संवृद्धिहेतुः महाविभूतेरवलोको तो हि अन्नो नैवोपपद्यते यदुत्तमस्य नूनं वतैतद् ममो दुर्भगस्यो शश्यद्दरिद्रस्यो संवृद्धिहेतुः महाविभूतेर् रवलोकतो हि अन्नो नैवोपपद्यते यदुत्तमस्य ननु अब्रुवानो दिशते समक्षं जाचिष्णवे भूरियपि भूरिभोयः पज्जन्नवत्त्वत् स्वयं मिक्षमानो दशार्हुकानां ऋषभः शखामि किञ्चिद् करोति उर्वपि उर्वपि किञ्चित् करोति उर्वपि यत् सदत्तं सुहृत्कृतं फल्गुयोपि भूरिकारि मयोपनीतं पृथुकैको मुष्टिं प्रत्यग्रहित प्रीतियुतो महात्मा तस्यैव मे सौहृदो सख्यो मैत्रीदास्यं पुनर्जन्मनि जन्मनि सात् महानुभावेन गुणालयेन विसज्जतस्तत्पुरुषो प्रसङ्गः भक्तायोच्चित्रा भगवान् हि सम्पदो राज्यं विभूतिर्न समर्थयति अजः अदीर्घो बुधायो विचक्षणः स्वयं पश्यन् निपातं धनिना मदोद्भवन् भक्तायो चित्रा भगवान् हि सम्पदो राज्यं विभूतिर्न समर्थयति अजः अदीर्घो बुधायो विचक्षणः स्वयं पश्यन् निपातं धनिना मदोद्भवम् इत्थं व्यवसितो बुद्ध्या इत्थं व्यवसितो बुद्ध्या भक्तोऽतीव जनार्दने विषयानो जायया त्यक्षानो
भुभुजे नाति रामपटः तस्यो वै देवो देवस्य हरेर्जगोपतिः प्रभो ब्राह्मणः प्रभवो दैवं न भित्तो विद्वते परम् एवं विप्रो भगवत् सुहृत् तदा दृष्ट्वा सहृत्वैरजितं पराजितं तद्ध्यानो वेगोद्ग्रथितात्मो वन्दनस्तद्धामो लेभे अचिरतः सतां गतिम् एवं स विप्रो भगवत् सुहृत् तदा दृष्ट्वा स्वभृत्वैरजितं पराजितं तद्ध्यानो वेगोद् ग्रथितात्मो वन्दनस्तद्ध्याम लेवे च अचिरतः सतां गतिम् एतद् ब्राह्मण देवस्य श्रुत्वा ब्राह्मणतां नरः लब्धभाव भगवती कर्म बन्ध्याद् विमोच्यते इति श्रीमद्भागवत महाभारत परमहंस संहितायां वैयासिक्यां दशमस्कन्धे पृथुको पृथुकोपख्यानम नामो एकाशीतितमोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापर्व परमहंस संहितायां वैयासिक्यां दशमस्कन्धे दाशीतितमोऽध्यायः प्रारम्भः दाशीतितमोऽध्यायः प्रारम्भः। श्रीशुकुवाच अथैकदारवत्यां वसतो रामकृष्णयोः सूर्योपरागः सुमहान् आसीत् कल्पक्षये यथा तं ज्ञात्वा मनुजा राजन् पुरस्तादेव सर्वतो समन्तो पञ्चकं क्षेत्रं जजुः श्रेयो विदित्सया निक्षत्रियां महिं कुर्वन् रामः शस्त्रभृताम्बरः निपानं रुधिरौघेण यत्र चक्रे महाह्रदान ईजे च भगवान् रामो यत्रास्पृष्टोऽपि कर्मणा लोकं संग्रहयन् निशो अथान्यो अघाप अपनुत्वये महत्यां तीर्थयात्रायां तत्रागम महत्यां तीर्थयात्रायां तत्रागन तत्रागनो भारती प्रजा वृषश्चो तथा क्रूरो वसुदेवाहुकादयोः जजुर्भारतो तत्क्षेत्रं स्वाघं खपैष्णवः गदो प्रद्वन्वो सांबाद्यः सुचन्द्रो शुकसारणै अस्ते अनिरुद्धो रक्षायां कृतो वर्मा च जूथपः ते रथैर्देवोधिष्णाभै हयैश्च तरलप्लवै गजैर्नदद्भिराभैर्निभिर्विद्याधरो द्विभिः ते रथैर्देवोधिष्णाभैर्हयश्च तरलप्लवै गजैर्नदद्भिरभ्राभ्रैर्निभिर्विद्वाधरो द्विभिः वैरोचन्त महातेयः पथि कञ्चन मालिनः दिव्यस्रग्वस्त्रो सन्याहां कलत्रयी खेचरा इव तत्रो स्नात्वा महाभागा उपश्यो सुसमाहितः ब्राह्मणेभ्यो ददुर्धेनुर्वासहस्रग् रुक्ममालिनी तत्रो स्नात्वा महाभागा उपश्यो सुसमाहितः ब्राह्मणेभ्यो ददुर्धेनुर्वासहस्रग् रुक्ममालिनी रामो हृदेषु विधिवत् पुनराप्लुतो वृषयोः दधुः शन्यं द्विजाग्रेभ्यो कृष्णेनो भक्तिरस्तु इति स्वयं च तदनु ज्ञाता वृषयोः कृष्णदेवतः भुक्
भुक्त्वो उपो बिभीषु कामं स्निग्धो छायांग्रीपां घ्रिषु तत्रागतांस्ते ददृशुः सुहृद् संबंधिनो निपानो मत्सो उशीनरो कौशल्यो विदर्भो कुरुसृंजयान काम्बोजो कैकयानो मद्रानो कुन्तीनानर्तो केरलानो अन्यांश्चैवात्मपक्षीयानो परांश्च शतशो निप नन्द्यादीनो सुहृदो गोपानो गोपीश्चोत्कुंठिताश्चिरम् अन्य अन्नो दर्शनो हर्षो रंहसा प्रत्फुल्लो हृद्भक्तो सरोरुह श्रियः आश्लिष्यकारं नयनोई स्रवज्जला हृष्वत्वचो रुद्धगीरो जजुर्मुदम् स्त्रियश्च संविक्षो मिथो रति सौहृद स्मितामला पांग्योदृशो अभीरभीरे स्तनै स्तनानो कुमकुमो पंकुरुषितानो निहत्तो दोर्भी प्रणयाश्रु लोचना ततो अभिवाद्यते वृद्धानो जविष्ठैरभिवादितः स्वागतं कुशलं पृष्ट्वा चक्रुः कृष्णकथामिथः पृथ्वा भातॄण सश्रेण भिक्षो तत्पुत्रानो पितरौ अपि भातृपतिर्मुकुन्दञ्च जहुः संख्योथयाशुचः श्रीकुन्तीवाच आर्यो भातरो अहं मन्ये आत्मानं अकृताशीषं जद्वा आपत्सु मद्वार्तां नानुस्मरोथो सत्तमः सुहृदो गतयोः पुत्रा भ्रातरोः पितरौ अपि नानुस्मरन्ति सज्जनं शशो दैवम् अदक्षिणम् श्रीवसुदेव उवाच अम्बो मास्मान् असु यथा दैव किरणकान नरान ईशस्य हि वशे लोकः कुरुते कार्योते अथवा कंसो प्रतापीतः सर्वे वयं जाता दिशां दिशं एतरिव पुनः स्थानं दैवेनासादिता शस्य श्री सुकुवाच वसुदेव उग्रो सेनाद्वैर्जदुभिस्ते अर्चिता नृपः आसन्नच्युतो सन्दर्शो परमानन्दनिवृतः भीष्मो द्रोणो अम्बिका पुत्रो गान्धिनी सुता तथा सादुरः पाण्डवः कुन्ती सञ्जयो विदुरः कृपः कुन्तीभोजो विराटश्च भीष्मको नग्नजित् महान् पुरुजित् द्रुपदः शल्लो धृष्टकेतुः सकाशिराट् काशिराट् दमघोषो विशालाक्षो मैथिलो मद्रकेकयौ जुधामन्नुः सुशर्मा च सुता बाल्यकादयः राजानो ये च राजेन्द्रो युधिष्ठिरमनोव्रता श्रीनिकेतं वपुः सौरेः शास्त्रिकं वीक्ष विस्मितः अथो ते रामकृष्णाभ्यां सम्यक् प्राप्तो समार्हना सशंसुर्मुदा युक्ता वृषीण कृष्णपरिग्रहान् अथो ते रामकृष्णाभ्यां सम्यक् प्राप्तो समार्हाणः सशंसुर्मुदिता युक्ता वृषीण कृष्णपरिग्रहान् अहो भोजपते जुयम् अहो भोजपते जुयम् अहो भोजपते जुयम् अहो भोजपते जुयम् जन्मभाजो निनामिहो यत् पश्यथा सकृत् कृष्णं दुदर्शम् ओपि योगिनां
यद विश्रुति श्रुति नु तेदमल पुनाति पदावने जनोपयश्चो वचश्चो शास्त्रम याद विश्रुति श्रुति नु तेदम अमलम पुनाति पदावने जनोपयश्चो वचश्चो शास्त्रम भूः कालो भर्जितो भागापि जदंग्री पद्मस्पर्शोत्थो शक्तिरभिवर्षति नो अखिलार्थानो तद्दर्शनो स्पर्शानुपथो प्रजल्पो सज्जासनासनो सनोशो जौनो सपिण्डबन्ध येषां गृहे निरयवत्मनि वर्त्मनाम्ब सर्गापवर्गो विरामः सयामास विष्णु तद्दर्शनो स्पर्शनानुपथो प्रजल्पो सज्जासनासनसो सौनो सपिण्डबन्धः येषां गृहे निरयवत्मनि वर्तताम्ब स्वर्ग सर्गापवर्ग विरमः स्वयमास विष्णु तद्दर्शनो स्पर्शनानुपथो जल्पो सज्जासनो सौनो सपिण्डबन्ध येषां गृहे निरयवत्मनि भत्वताम्ब स्वार्गो सर्गापवर्ग विरमः स्वयमास विष्णु श्री सुकुवाचो नन्दस्तत्र जदूनो प्राप्तानो ज्ञात्वा कृष्णो पुरोगमानो तत्रागमद्वृतो गोपै रणः स्थातैर्दिदृक्षया तं दृष्टा वृषयो हृष्टस्तन्यो प्राणनिवामिवोत्थितः परिषज्जिरे गाढं चिरोदर्शनकातरः वसुदेवः परिषज्जो संप्रीतः प्रेमविह्वलः स्मरन् कंसकृतान् क्लेशान् पुत्रान्यासञ्च गोकुले कृष्णरामौ परिष्वज्जो पितरौ अभिवाद्य च न किञ्चन च तु प्रेम्णा साश्रुकण्ठौ कुरुद्वः तौ आत्मासनमारोप्यो तौ आत्मासनमारोप्यो तौ आत्मासनमारोप्यो बाहुभ्यां परिरभ च चशोदा च महाभागा सुतौ विजहतु शुचः रोहिणी देवकी चाथो परिष्वज्जो ब्रजेश्वरीं स्मरन्तौ तत्कृतां मैत्रीं बाष्पकण्ठौ समुचतु का विस्मरेतो वां मैत्रीमणिवृतां ब्रजेश्वरी अवाप्पापैन्द्रमैसर्यं यस्यानेहोपतिक्रिया एतावद्दृष्टो पितरो युवयोः स्म पित्रोः सम्प्रीणनम् अभ्युदयो पोषणपालनानि एतावद्दृष्टो पितरो युवयोः स्म पित्रोः सम्प्रीणनाभ्युदयो पोषणो पालनानि प्राप्पोषोतुर्भवति पक्षो ह यद्वदक्षोर्न्यास्तौ अकुत्रो च भयौ न सतां परं स्वा एतावद् पितरो युवयोः स्म पित्रोः सम्प्रेरणाभूदयो पशनो पालनानि प्राप्पोषोतुर्भवति पक्षो ह यद्वदक्षोर्नस्तौ अकुत्रो च भयो न सतां परं स्म एतावद् दिष्टपितरो युवयोः स्म पित्रोः
संप्रणना भूतयो पोषणो पालनानि प्राप्यशोतुर्भवति पक्षो पक्षो ह यद्वद् अक्षोर्न्यास्तौ अकुत्र च भयो न सतां परं स्व एतावद्दृष्टो एतावद्दृष्टो पितरो जुवयोः स्म पित्रोः सप्रणना भूतयो पोषणो पालनानि प्राप्यशोतुर्भवति पक्षो ह यद्वद् अक्षोन्यस्तौ अकुत्र च भयो न सतां परं स्व श्री सुकवाचो गोपश्च कृष्णम उपलब्धो चिरादविष्टम श्री सुकवाचो गोपश्च कृष्णम उपलब्धो चिरादविष्टम यत् प्रेक्षणे दिशिषु पक्षकृतं सपन्ति दृग्भिर्हृदि कृतमलं परिरभ्यो सर्वाः स्तद्भावमापूरति नित्यो जुजां दुरापं शिशुकुवाचो गोपश्च कृष्णम् उपलभ्य चिरादविष्टं यत् प्रेक्षणे दृशिषु पक्षकृतं सपन्ति दृग्भिर्हृदि कृतमलं परिरभ्यो सर्वाः तद्भावं मापुरोपि नित्यजुजां दुरापम् भगवांस्तास्तथा भूता विरक्ति उपसंग उपसंगतः आश्लिषानामयं पृष्ठा प्रहसन्निदम् अवब्रीत् उपि स्मरथो न शक्षः शानम् अर्थो चिकीर्षया गतांश्चिरायायितान् शत्रु पक्षो क्षपन चेतस उपि अवधायथास्मान उपि अवधायथास्मान सिद् अकृतज्ञाभिशंकया नूनं भूतानि भगवान् जुनक्ति विजुनक्ति च यथा ओपि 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 अवधायथास्मान ओपि अवधायथास्मान स्विद् अकृतज्ञाभिशंकया नूनं भूतानि भगवान् जुनक्ति विजुनक्ति च वायुर्यथा घनानेकं त्रीणं तूलं रजांसि च संयोज्याक्षिपति भूयस्तथा भूतानि भूतकृत् मयि भक्तिरिहि भूतानाम् अमृतत्वाय कल्पते दृष्टा यदासीत् मत्स्नेहो भवतीनां मदापनः अहं हि सर्वभूतानाम् आदिर् अन्तो अन्तरं बहिः भौतिकानां यथाक्षम् बाभूर्वायुर्ज्योतिरंगना अहम हि सर्वभूतानाम् आदिरन्तो अनन्तरं बहि भौतिकानां यथा खं वायुर्वायुज्योतिरंगना अहम हि सर्वभूतानाम् आदिरन्तो अनन्तरं बहि भौतिकानां यथा खं बाभूर्वायुर्ज्योतिरंगना एवं हि एतानि भूतानि भूतेषु आत्मात्मना ततः एवं हि एतानि भूतानि भूतेषु आत्मात्मना ततः भौमं एवं हि एतानि भूतानि भूतेषु आत्मात्मना ततः उभयं मयि अथोपरे पश्यता आभातमक्षरे शिशुवाचो आध्यात्मशिक्षया गोप्पो एवं कृष्णेन शिक्षितः शिशुवाचो आध्यात्मशिक्षया गोप्पो एवं कृष्णेन शिक्षितः
तदनु स्मरण ध्यास्तो जीवकोशास्तमाध्यगम आहुष्चते नलिननाभ पदारविंदम योगेश्वर हृदि विचिन्तमगाधबोधै संसारकूपपतितोत्तरणावलम्यं गेहं जुषामपि मनसि उदीयात् सदान आहुश्च ते नलिननाभपदारविन्दं योगेश्वरैर्हृदि विचिन्तमगाधबोधै संसारकूपपतितोत्तरणावलम्यं गेहं जुषामपि मनसि उदीयात् सदान इति श्रीमद्भागवते महापरमहंस संहितायां वैयासिक्यां दशमस्कन्दे वृषिगोपसङ्गमो नाम दाशीतितम अध्यायः समाप्तः अथो श्रीमद्भागवते महापरमहंस संहितायां वैयासिक्यां दशमस्कन्दे त्र्यशीतितम अध्यायः प्रारम्भः शिशुक उवाच शिशुकुवाच अथानुगृह्य भगवान् गोपीनां सगुरोर्गतिः युधिष्ठिरं मता पृच्छत् सर्वांश्च सुहृदाभयं त एवं लोकनाथेन परिपृष्टः सुसत्कृतः प्रत्युचोर्हृष्ट मनसोस्तत्पादीक्षाहताहतांहस शिशुकुवाच तथानुगृह्यो भगवान् गोपीनां स गुरुर्गतिः युधिष्ठिरं मता पृच्छत् सर्वांश्च सुहृदाभयं त एवं लोकनाथेन परिपृष्टः सुसत्कृतः प्रत्युचोर्हृष्टमनसस्तत्पादीक्षाहताहस कुतो असीभं तच्चरणाम्बुजासवं महात्मनस्थो मुखो निःसृतं कचिन् कुतो असीभं तच्चरणाम्बुजासवं महात्मनस्थो मुखो निःसृतं कचिन् पिबन्ति चे कर्णपुटैरलं प्रभु देहं भृतां देहकृत् श्रुतिच्छिदम् हित्वात्म हित्वात्मधामो विदुतात्मकृतो हित्वात्मधामो विदुतात्मकृतत्ववस्थानमानन्दो संप्लवो मखण्डकुण्ठता हित्वात्मधामो विदुतात्मकृतत्रवस्थानम् आनन्दसंक्लवो अखण्डमकुण्ठबोधम् हित्वात्मधामो विदुतात्मकृतत्रावस्थामानन्दसंक्लवो मखण्डकुण्ठो बोधम् हित्वात्मधामो विदुतात्मकृतो त्रावस्थमानन्दसंप्लवो मखण्डमकुण्ठबोधम् हित्वात्मधामो विदुतात्मकृतो त्रावस्थमानन्दसंप्लवो मखण्डकुण्ठबोधम् कालोपसृष्टो निगमाबनो आत्मयोगमया कृतिं परमहंसगतिं नतास्म श्रीशिवाच इति उत्तमश्लोको शिखामणिं जनेषु अभीष्टुवत् स्कन्धोको कौरवस्त्रियः श्रीशिवाच इति उत्तमश्लोको शिखामणिं जनेषु अभीष्टुवत् स्कन्धोको कौरवो स्त्रियः श्रीशिवाच इति उत्तम श्लोको शिखामणिं जनेषु अभीष्टुवत् स्मु अभीष्ट श्रीशिवाच
इति उत्तम श्लोक शिखामणिं जनेषु अभिष्टुवत्सु अंधोको कौरवो स्त्रियः समेत गोविंद कथा मिथो अग्रिण्यं स्त्रीलोक गीतः सिनु वर्णयामि। श्री ऋषि उवाच इत्युत्तम श्लोको शिखामणिं जनेषु अभिष्टुवत्सु अंधोको कौरव स्त्रियः समेत गोविंद कथा मिथो अग्रिण्यं स्त्रीलोक गीता सिनु वर्णयामि ते। श्री द्रौपदी उवाच हे वैधर्वाच्युत भद्रे हे जाम्बवती कौशले हे सत्वभामी कालिंदी सैव्ये रोहिणी लक्षणे हे कृष्ण पत्नो एतत् नो ब्रूतो वो भगवान स्वयं उपजेमे यथा लोकम अनुकुर्वन् समायय। सिरुकुन्वाच चोद्दायो मार्पयितुम् उद्यतो कार्मुकेषु राजसु अजेयो भटो शेखरी तांग्रिरेण। सिरुकिन्वाच चैद्दायो मार्पितुम् उद्यतो कार्मुकेषु राजसु अजेयो भटो शेखरी तांग्रिरेणु निन्ने मृगन्द इवो भागम अजारी जुथात् तत्श्रीनिकेत चरणोस्तु ममार्चनायो। से सत्वभमवाचो जो मे सनाभिबधो तप्त हृदा ततेन लिप्ताभि शापम मपाक्रष्टुम उपाजहार जित्वार्खो राजमखो रत्नो मदात् सतेन भीतः पितादि शतो मां प्रभवेयोऽपि दत्ताम्। श्री जाम्बवती वाचो विज्ञायो देहकृद् अमुम निजनाथ दैवं सीतापतिं त्रीनवान्यम अमुना अभो युद्धात्। जाम्बवती उचो प्राज्ञायो देहकृद् अमुम निजनाथ दैवं सीतापतिं त्रीनवो हानि अमुना अभ्युद्धात् ज्ञात्वा परीक्षित उपाहरदर्हणम् मां पादौ प्रगृह्यो मनिना अहम् अमुषदासि। श्री कालिन्दुवाचो तपश्चरन्ति इमाज्ञायो सपादस्पर्शनाशाय शक्षो अपेत्ता गृहीत्मानिं सो अहम् तद्गिहमाञ्जनि। श्री भद्रुवाचो जो मां स्वयंवरो उपेत्तो विजित्त भूपानो निन्ने सयूथ गमीमात्मबलिं दीपारि। श्री भद्रुवाचो जो मां स्वयंवरो उपेत्तो विजित्त भूपानो निन्ने सयूथ गमीमात्मबलिं दीपारि भात्रिंश्च मे अपकुरुतो सपूरं श्रियौ कस्तस्यास्तु मे अनुभवम् अङ्घ्रिवने जनत्वं जो मां स्वयंवर उपेत्तो वियुत्तो भूपानो निन्ने स्वायुथो गमीवात्मबलिं दीपारिः भात्रिंश्च मे अपोकुरुतो सपूरं श्रीयौकोस्तस्यास्तु मे अनुभवम् अङ्घ्रिवने जनत्यं। श्री सत्तोवाचो सप्तो क्षणो अतिबलो वीर्यो सुतीक्ष्णो शृङ्गान
श्री सत्तोवाचो शक्तो क्षणोति बलो वीर्यो सुतीक्ष्णो श्रृंगानो पित्राकृतानो क्षितिपो वीर्यो परीक्षणायो तानो वीरो दुर्मदो अहनः स्तरसा निगृह्यकीर्णनो बबन्धोः यथा शिशवो अजतो कान। श्री सत्तोवाचो शक्त क्षण अति बलो वीर्य सुतीक्ष्ण श्रृंगान पित्रा कृतान क्षितिपो वीर्य परीक्षणाय तानो वीरो दुर्मदो हनस्तरसा निगृह्य किरणो बबन्धो ह यथा शिशवो अजतो कान। ज इत्थं वीर्यशुल्कां मा दासीभिश्चतुरङ्गिणीं पथि निर्जितो राजन्यानो निन्नीतदस्समस्तु मे। श्रीमित्रविन्दौचु पिता मे मतुलेयायो स्वयं आहूय दत्तवान् कृष्णे कृष्णायो तच्चित्याम् मक्षौहिण्या सखी जनै। श्रीमित्रोविन्दोवाचो पिता मे मातुलेयायो स्वयं आहूयो दत्तवान् कृष्णे कृष्णायो तच्चित्याम् मक्षौहिण्या सखी जनै। अश्वमे पादु संस्पर्शो भवेज्जन्मनि जन्मनि कर्मभिर्ब्रह्ममानाया जेन तच्छ्रेयो आत्मनः। श्रीलखनुवाचो ममापि राज्ञच्युतो जन्मकर्म श्रुत्या मुहुर्नारदो गीतमासः चित्यं मुकुन्द किलो पद्महस्तया वृतः सुसंमृशो विहाय लोकोपान। ज्ञात्वा मम मतं स्वाध्वी पिता द्विहितृवत्सलः बृहत्सेन इति ख्यातस्तत्रोपायम् अचीकरत् यथा स्वयं वरे रागी मत्सह पार्थिवसया कृतः अयन्तु बहिराच्छन्नो दृश्यते स जले परं श्रुत्वैतत् सर्वतो भूपा आजजुर्मत्पितुः पुरं सर्वतो भूपा आजयुर्मत्पितुः पुरं सर्वास्त्रशस्त्रो तत्त्वज्ञा सोपाध्यायः सहस्रशः पित्रा सम्पूयितः सर्वे यथा वीर्यं यथा वयः आददुः स्वस्वरं चापं विद्धुं पापर्षदी मध्यः आदायो वैसृजन केचित् सज्जं कर्तुम् अनीश्वरः आकुष्ठं जां समुत्कृष्टो पेतुरेके अमुना आहता सज्जं कृत्वा परे वीरा मागोधाम्बहस्तो चेदिपः भीमो दुर्योधनः कर्णो नाभिदंस्तदवस्थितिं मत्साभासं जले वीक्षो ज्ञात्वा च तदवस्थितिं पार्थो यत्तो असृजद्बाणं नाच्छिनात् पप्रिषे परं राजन्येषु निवृतेषु भगवान् धनुरादायो
सज्जं कृत्वाथो लीलया तस्मिन् संधायो भीषिकं मत्सं विक्षो सकिज्जले चित्ते यूषाणापातयत् तं सूर्ये चाभिजीति स्थिते दिवि दुन्दुभयो नेदुर्जयो शब्दो जुता भुवि देवाश्चो कुसुमा सारानो मुमुचूर हर्षो विह्वलः तद्रंगो माविशमहं तद्रंगो माविशमहं कलो नूपुराभ्यां पद्भ्यां प्रगृह्य कनकोज्ज्वलरत्नो मालं नूतने निबियो नूतने निबियो परिधायो च कौशिकाग्रे सब्बेड़ हासपदना कवरी धृतस्रक् तद्रंग माविशमहं कलोनूपुराभ्यां पद्भ्यां प्रगृह्य कनकोज्ज्वलो रत्नमालं नूतने निबियो परिधायो च कौशिकाग्रे सब्बेड़ हासपदना कवरी धृतस्रक् उन्नीय भक्तम उरु कुंतलो कुंडल तिट गंडस्थलम शिशिर हासो कटाक्षमक्षय राज्ञो निरीक्षो परितः सनकैर मुरारिर अंशे अनुरक्तो हृदया निदधे समालम तावद मृदंग पटहा शंको भेरजा नकादयो निनेदुर्नटो नर्तक्यो नृतुर्गायका यज्ञो एवं वृते भगवती महेशे निपजूतपः न सेहिरे जाज्ञो सेनि स्पर्धन्तो हृच्छयातुरः मां तावद् रथमारप्य हयो रत्नो चतुष्टयम् सारंगो उद्यम्यो सन्नद्ध तस्थो बाजो चतुर्भुज दारुकोश्चदयामासो कांचनोपोस्करं रथं मिशतां भुभुजां राज्ञी मृगानां मृगराणिव ते अश्वसज्जन्तो राजन्न निषेधुं पथिकेचन संयत्ता उद्धृते श्वासा ग्रामसिंहा यथा हरिं ते अश्वसज्ज ते अश्वसज्जन्तो राजन्य निषेधुं पथि केचन संयत्ता उद्धृते श्वासा ग्रामो सिंहा यथा हरिं ते सारंगच्युतो बाणो घोयि कृतो बाहवाङ्घ्रिकन्दरः निपेतु प्रधने केचिद् एके संत्याज दुद्रुवुः ततः पुरीं यदुपतिरत्यालङ्कृतां रविच्छदध्वजो पटुचित्रतोरणं ततः पुरीं यदुपतिरत्यालङ्कृतां ततः पुरीं यदुपतिरत्यालङ्कृतां रविच्छदध्वजो पटुचित्रतोरणं कुशस्थलिं दिवि भुवि चाहि संस्तुतां समाविशाद तरणीरिव स्वकीर्तनं पितामि पूजयामासो सुहृत् सम्बन्धि बान्धवान् महार्हो वासो अलङ्कारै सज्जासनो परिच्छदै दासीभिः सर्वो सम्पद्भिर्भटे भो रथवाजिवि आयुधानि महार्हानि ददु पूर्णस्य भक्तितः आत्मा रामस्य तस्य मा
वयंबई गृहा गृहोदासिका सर्वो संगो निवृत्त्वाध्या तपसा च बभूविमो महिष्यो वाचु भौमं निहत्तो सगणं जुधीते रुध्या ज्ञात्वाथो न क्षिति जये जितराजकन्या निर्मुच्चो संस्कृति विमक्षणम अनुस्मरन्ति पादाम्बुजं परिनिनायो ज आप्तकामः न वयम् साध्वी साम्राज्यम् स्वराज्यम् भोज्यम् अपि उत न वयम् साध्वी साम्राज्यम् स्वराज्यम् भोज्यम् अपि उत वैराज्यम् पारमिष्ठञ्च नानन्त्यम् बाहरेः पदम् कामयामहो एतस्य श्रीमद्पादरजः श्रियः कुचो कुम्कुमो गन्धाढ्यं मूर्धा बोढुं गदाभृतः व्रजस्त्रियो यद्वाञ्छन्ति पुलिन्दस्त्रीण विरुदः गावश्चारयतु गोपा पादस्पर्शं महात्मनः इति श्रीमद्भागवतजी महाप्रणय परमंस संहितायां वैया शिक्षा दशमस्कंदे त्र्याशीतितमोध्यायो समाप्तः। अथो श्रीमद्भागवतजी महाप्रणय परमंस संहितायां वैया शिक्षा दशमस्कंदे चतुरशीतितमोध्यायो प्रारंभः। शिशुकुवाचो श्री सुकुवाचो श्रुत्वा पृथा सुबलपुत्री अथो जाज्ञसेनी माधव्यथो क्षितिपवत्न उतोषगोप्य। श्री सुकुवाचो श्रुत्वा पृथा सुबलपुत्री अथो जाज्ञसेनी माधव्याथो क्षितिपवत्न उतोषगोप्य। कृष्णे ओपि अखिलात्मनि हरौ प्रणयानुबन्धं सर्वा विस्मरति शिशुकुमाचो श्रुत्वा पृथा सुवलपुत्री अथो याज्ञसेनि माधव्याथो क्षितिपपत्न उतो स्वगोप्य। कृष्णे उपि अखिलात्मनि हरु प्रणयानुबन्धं सर्वा विस्मृतुरलम् अश्रुकलाकुलाक्षः इति सम्भाषणं मानुषु इति संभाषो मानसु इति संभाषो मानसु स्त्रीभिः स्त्रीषु निभिर्निषु आजजोर्मुनयस्तत्र कृष्णरामदिदृक्षया दैपायनो नारदस्य चव्यान देवल असीतः विश्वामित्रो शतानन्दो भरद्राजोऽथो गौतमः। दैपायनो नारदस्य चावनो दिवलो अशीतः विश्वामित्रो शतानन्दो भरद्राजोऽथो गौतमः। रामः सशिष्यो भगवान् वसिष्ठो गावलो भृगुः पुलस्तः कश्यपो अत्रिश्च मार्कण्डेयो बृहस्पतिः द्वितस्त्रितश्चैकतश्च ब्रह्मपुत्रास्तथाङ्गिरा अगस्तो जाज्ञवल्क्यश्च वामो देवादय अपरे तान् दृष्ट्वा सहसोत्थायो प्रगासीनानृपादयोः पाण्डवाः कृष्णरामौश्च
प्रणेमोर विश्ववंदितान तान अनर्चोर यथा सर्वे सहो रामोच्युतो अर्चयत स्वागता सनो पद्यार्घो माल्यो धूपानुलेपनै उवाच सुखमासिनानो भगवान् धर्मगो गुप्तनु सदशः सदशहस्तस्यो महतो जतो वाचो अनुसन्नतः श्री भगवान वाचो अहो वयम् जन्म भृतो लब्धम् क्रास्नेन तत्फलम् देवानाम् उपि दुष्प्रापम् यद्योगेश्वर दर्शनम् श्री भगवान वाचो अहो वयम् जन्म भृतो लब्धम् क्रास्नेन तत्फलम् देवानाम् उपि दुष्प्रापम् यद्योगेश्वर दर्शनम् किं स्वाल्पो तपसाम् नेनाम अर्चायाम देव चक्षुषाम दर्शनो स्पर्शनो प्रश्नो प्रभवो पादार्चनादिकम् नहि अस्मायनि तीर्थानि नहि अस्मायानि तीर्थानि न देवामृच्छिलामयः ते पुनन्ति उरुकालेन दर्शनादेव साधवः नाग्नेर्न सूर्यो न च चन्द्रतारका न भूर्जलं खं शशनो अथो वाङ्मनः उपासीता भेदकृतो हरन्ति अहं विपश्चितो घ्रन्ति मुहूर्तसेवया जस्वात्मबुद्धिः कुनपे त्रिधातुके स्वाधि कलत्रादिषु भूमो इज्जधि जत्तीर्थबुद्धि सलिले न कर्हि चित् जनेषु अभिज्ञेषु स एव गोखरः श्री सुकुवाचो निशम इत्थं भगवतो कृष्णस्वाकुण्ठमेदस वचो दुरन्वयं विप्रास्तूषिमासन् भ्रमध्रियः चिरं विमिश्रमुनयो ईश्वरशेषितवतां जनो संग्रोहो इति उचु स्मयन्तस्तां जगद्गुरुं श्रीमुनयोचु जन्मायया तत्तो विद उत्तमा वयम् विमोहिता विश्वसृजाम् अधीश्वरः यदि शीतो वयाति गूढो इहया अहो विचित्रं भगवद् विचेष्टितम् अनिहो एतद् बहुधैको आत्मना सृजति अवति अति न वर्धते यथा भौमैर्हि भूमिर्बहुनाम रूपिणी अहो विभिन्नश्चरितं विरम्बनम् अथापि काले स्वजनाभिगुप्तये बिभर्षि सत्यं खलु निगृहाय च स्वलीलया वेदपथं सनातनं वर्णाश्रमात्मा पुरुषो परो भवान् ब्रह्मोते हृदयं शुक्लं तपः साध्याय संयमै यत्रोपलब्धं सद्व्याप्तम् अव्याप्तं च ततो परम् तस्माद् ब्रह्मकुलं ब्रह्मं शास्त्रोज्जोनेस्तु स्त्वम् आत्मनः सभाजयसि सध्याम तद्ब्रह्मणाग्रणीर्भवान् अद्दो न जन्म साफल्यं विद्यायास्तपसो दृशः तया संगमो सद्गत्या जद अन्तं श्रेयसां परः नमस्तस्मै भगवते कृष्णाय कुण्ठमेदसि सजोगमायाच्छन्न महिमने परमात्मने न जं विदन्ति अमि भूपा एकारामश्च विषयो मया जवनिकाच्छन्नो
मात्मानं कालमेश्वरं यथा सयान पुरुषो आत्मानं गुण तत्त्वदृक् नाम मात्रेन्द्रियाभातं न वेदो रहितं परम् एवं त्वा नाम मात्रेषु विषयेषु इन्द्रिये हया मायया विभ्रमच्चित्तो न वेदो स्मृति उपपल्लवात् तस्मात् तस्याद्दो तस्याद्दोते दृशीषीमाङ्घ्रि मघोघो मर्षतीर्थास्पदं हृदि कृतं सुविवक्को योगै तस्याद्दोते तादृशीमाङ्घ्रि मघोघो मर्षतीर्थास्पदं हृदि कृतं सुविवक्को योगै तस्याद्दोते ददृशीमाङ्घ्रिं मघोघोमर्षो तीर्थास्पदं हृदि कृतं सुविपक्को योगै उत्सिक्तो भक्ति उपोहता सयोजीवकोशा आपूर्भगवद्गतिमथानुगृहान् भक्तान् श्रीसुकुवाच इत्वानुज्ञाप्यो दशार्हं धृतराष्ट्रं युधिष्ठिरं राजर्षे साश्रमान् गन्तुं मुनयो दधिरे मनः तद्वीक्षो तानुपव्रज वसुदेवो महायशः प्रणम्य चोपसंगृह्य बभासेदं सुयन्त्रितः शिवसुदेव उवाच नमो वा सर्वदेवेभ्यो ऋषयोः श्रोतुमर्हत कर्मणा कर्मनिहारो यथा सात् नास्तदुच्यताम् श्री नारद उवाच नाति चित्रमिदं विप्रा वसुदेवो बुभुत्स्वया कृष्णं तमार्भकं जन्म पृच्छति श्रेयो आत्मनः सन्निकर्षो अत्रो मर्तानां अनादरकारणं सन्निकर्षो अत्रो मर्तानां अनादरकारणं गाङ्गं हित्वा यथान्यः अन्याम्बोस्तत्रोत्रो याति शुद्धहि सन्निकर्षो अत्रो मर्तानां अनादरकारणं गाङ्गं हित्वा यथा अन्याम्बस्तत्रोत्रो याति शुद्धहि जस्वानुभूतिः कालेन लयोत्पत्त्वादीनाश्यो वै सतो अन्नस्माच्च गुणतो नु कुतश्च न रिष्वति तं क्लेशकर्म परिपाकगुणप्रवाहै तं क्लेशकर्म परिपाकगुणप्रवाहै रव्याहतानुभवमीश्वरम् अद्वितीयं प्राणादिभिः स्वाविभवैरुपगूढमन्यो मन्ये तो सूर्यमिव मेघो हिमोपोरागै अथो उचूर्मुनयो अथोचूर्मुनयो राजन्याभ्यासान् अनकदुन्दुभिं सर्वेषां शृण्णतां राज्ञां तथैवाच्युतो अच्युत रामयोः कर्मणा कर्मनिहारायो एषो साधुनिरूपितः कर्मणा कर्मनिहारायो कर्मणा कर्मनिहारो एषो साधुनिरूपितः यच्छ्रद्धया जजेत् विष्णुं सर्वयोगेश्वरं मखै चित्तस्य उपशमो अयं वै कविभिः शास्त्रचक्षुषा
दर्शितः सुगमो योगो धर्मश्चात्मो मुदावह अयम् सस्तयनम् पन्थ्या द्विजातिर्गृहमेदिनः यच्छ्रद्धयाप्तो वित्तेन शुक्लेन यज्ये शुक्लो शुक्लेन यज्येत पुरुषः अयम् सस्तयनम् पन्था द्विजातिर्गृहमेदिनः यच्छ्रद्धयाप्तो वित्तेन शुक्लेन यज्येत पुरुषः वित्तैषणां यज्ञदानैर्गृहैर्दारो सुतैषणां आत्मो लोकैषणां देवकालेन विसृज्येद् बुधः ग्रामे त्यक्तैषणा सर्वे जुजोर्धीरास्तापो वनम् ऋणैः स्त्रीभिर्दिजो जातो देवर्षि पितॄणां प्रभो यज्ञाध्ययन पुत्रैः स्थानी अनिस्तिर्यो त्यजन् पतित ऋणैः स्त्रीभिर्दिजो जातु देवर्षि पितॄणां प्रभो यज्ञाध्ययन पुत्रैः स्थान्यो निस्तिर्यो त्यजन् पतित तम तु अद्दो मुक्तो दाभ्यां वै ऋषि पित्रोर्महामते त्वं तु अद्दो मुक्तो दाभ्यां वै ऋषि पित्रोर्महामते यज्ञैर्देववर्णं ममुच्य निरीणो असरणो भव तं तं तु अद्दो मुक्तो द्वाभ्यां वैरिषि पित्रोर्महामते यज्ञैर्देवर्णम् उन्मुच्यो निरिनो असरणो भवो वसुदेवो भवान् नूनं भक्त्या परमया हरिं जगतामीश्वरं प्रार्चो स यद्व्यां पुत्रतां गतः श्री सुकुवाच इति तद्वचं श्रुत्वा वसुदेव महामनः तान् ऋषीन् ऋतिजो वप्रेर्मूर्धन्यानम्यो प्रसाद्य च त एनं ऋषयो राजन् वृता धर्मेन धार्मिकम् तस्मिन्नाज जायन क्षेत्रे मखैरुत्तमो कल्पकै तद्दीक्षायां प्रवृत्त्वायं वृषयोः पुष्करश्रयः स्नातः सुवाससो राजन् राजानः सुष्ठु अलङ्कृतः तन् महिषश्चो मुदिता निष्ककण्ठो सुवाससः दीक्षाशालम् उपाजगमोरालिप्ता वस्त्रपानयोः नेदूर्मृदङ्गोपटोः शङ्खभेर्जानौकादयोः नन्ऋतुर्तटो नर्तक्यः नर्तकः तुष्टुभूषुतमागदः यज्ञुः सुकण्ठो गन्धर्वो सङ्गीतं सवत्रिकः त्वम् अभो सिञ्चन् विधिवाद् दत्तोमभ्यक्तो रित्यः त्वम् अभो सिञ्चन् विधिवाद् अक्तमभ्यक्तो रित्यः पत्नीभिरष्टादशभिः सोमराजोमिव उडुभिः ताभिर्जदुकुलो बलयैर् हारो नूपुरकुण्डलैः सालङ्कृताभिर्विभवौ दीक्षितो अजीर्णसंवृतः तस्य ऋतिजो महाराज रत्नो कौसेयो वासस स सदस्या विरेजुस्ते
यथा वृत्तो हनो अधरे तदा रामस्य कृष्णस्य स्वै स्वैर्बन्धुभिरन्वितौ विदेजुः स्वसुतैर्दारैर्जिवेशौः स्वविभूतिभिः इजे अनुयज्ञं विधिना अग्निहोत्रादिलक्षणै प्राकृत्वैर्विकृत्वैर्यज्ञैर्दव्यज्ञानो क्रियेश्वरम् अथो ऋत्तिगभो अददात् काले यथामनातं सदक्षिणा सालङ्कृतेभ्यो अलङ्कृतो गोभूकन्या महाधनः पत्नी संज्ञा जावभृत्वै पत्नी संज्ञा जावभृत्वैश्च ऋत्वा ते महर्षयोः सस्नो राम हृदे विप्राजमानो पुरा पुरोशरा पत्नी संजाजौ अवभृथैश्च ऋत्वा ते महर्षयो सस्नो राम हृदे विप्राजमानो पुरोशरा स्नातो अलंकारो वासांसि बन्दिभ्यो अददात् तथा स्त्रियः ततः सालंकृतो वर्णानम् आशाभ्यो अनेन पूजयत् स्नातो अलंकारो वसांसि बन्दिभ्यो ददात् तथा स्त्रियः ततः सालंकृतो वर्णाश्यभ्यो अनेन पूजयत् बंधुनो सदारानो स्वसुतानो पारिबर्हेण भूयसा विदर्भो कौशल कुरुनो काशी केकयो संयानो सदस्य ऋत्तिको सुरगणानो निभूतो पितृचारणानो श्रीनिकेतन मनोज्ञापो संसंतु प्रजजो क्रतुम धृतो राष्ट्र अनुजो पार्था भीष्मो द्रोणो पृथा यमौ नारदो भगवान व्यासः सुहृत् संबंधी बांधवः बंधुनो परिस्वज्यो जदूनो सौहृदाक्लिन्न चेतसः जजोर्विरह कृच्छेन स दिशांश्चापरे जनः नंदस्तु सहो गोपालैर् बृहत्वा पूजयार्चितः कृष्ण राम ग्रोशेना द्वैर् न्यवात्सित बंधुवत्सलः वसुदेव संजसोत्तीर्यो वसुदेव अंजसोत्तीर्यो वसुदेव अंजसोत्तीर्यो मनोरथो महार्णवम् सुहृद्वितः प्रतमनानन्दमाहो करे स्पृशन् शिवसुदुवाच भ्रातोरिषकृतः पाशो नृणां जस्नेहो संगीतः शिवसुदुवाच भ्रातोरिषकृतः पाशो नृणां जस्नेहो संगीतः तं दुस्तायम अहम मन्ने सुरानामोपि योगिनाम अस्माश्वा प्रतिकल्पियम यत् कृताज्ञेषु सत्वमयि मैत्र्यर्पिता फला चापि न निवर्तेतो कर्हिचित् प्राग कल्पाश्च कुशलम् भ्रातुर्वो नाचरामहि मधुना श्रीमदन्ध्याख्या न पश्यामहो पुरः शतः प्राक कल्पाच्च कुशलम् भ्रातुर्वो नाचरामहि अधुना श्रीमदान्धाख्या न पश्यामहो पुरः शतः
मा राज्यो श्रीरभूत्पुंस श्रेयस्कामस्यो मानदो सज्जनानु मा राज्यो श्रीरभूत्पुंस श्रेयस्कामस्यो नारद सजनानुतो बंधुनो वानपस्वती जयांध अंधद्रिक एवं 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 सौहृदो श्री सुकवाचो एवं सौहृदो शैथिल्य चित्तो श्री सुकवाचो एवं सौहृदो शैथिल्य चित्तो मानको दंदुभि रुरोदो तत् कृतं मैत्रीं स्मरन् अश्रु विलोचनम् नंदस्तु चक्षुः प्रियकृत प्रेम्णा गोविंदरामयो अद्य अद्य स इति मासं स्त्रीणो यदुभिर् मानितो अवसत् ततो कामयि पूर्यमानः स व्रजो सहो बान्धवः परार्धं परार्ध्यावरण परार्ध्यावरण क्षौमो नाना अर्घो परिच्छदै वसुदेव उग्रसेनाभ्यां कृष्णोद्भवो वसुदेव उग्रसेनाभ्यां कृष्णो उद्धवो बलादिभिः दत्तो मादायो परिवर्हं जापितो जदु जदुभि जजौ ततः कामै वर्ष ततः कामै पूर्यमानः सव्रजः स बान्धवान् परार्ध्याभरण क्षौमो नानानर्घो परिच्छदै वसुदेव उग्रसेनाभ्यां कृष्ण उद्धवो बलादिभिः दत्तम् आदायो परिवर्हं जापितो जदुभिर्जजौ नन्दो गोपाश्च गुप्तश्च गोविन्दचरणाम्बुजे मनः क्षिप्तं पुनः हर्तुर्निशामथुरां जजौ बन्धुषु प्रतिजातेषु वृषयोः कृष्णदेवतः भिक्षोपावृषमासन्यां जजुर्दारवतीं निपः जा बन्धु नन्दो गोपाश्च गोपश्च गोविन्दचरणाम्बुजे मनः क्षिप्तं पुनः हर्तुम् अनिशा मथुरां जयुः बन्धुषु प्रतिजातेषु वृषयोः कृष्णदेवता भिक्षोपावृषमासन्यं जजुर्दारोवतीं निपः जनेभ्यो कथयाञ्चक्रूर् जदुदेव महोत्सव यथासी तीर्थयात्रायन सुहृदर्शन दर्शनादिकम् इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयाशिक्षा दशमस्कन्धे तीर्थयात्रानुवर्णनं नाम चतुरशीतितमोऽध्यायः समाप्तः।